सदस्यपरिषदस्य छात्रा अस्मि। अद्य अहं संस्कृतशिक्षणसिद्धान्तः विषये किञ्चित् वदामि। शुद्धसंस्कृतस्य अवगमने भाषणे लेखने च व्याकरणम् अनिवार्यं भवति। भाषायाः एतविशेषता संस्कृतभाषायामपि तथैव घटिता भवन्ति यथा अन्यभाषासु नास्ति। संस्कृतभाषायाः शिक्षणम् अनेकेषु मनोवैज्ञानिकेषु व्यावहारिकसिद्धान्तेषु च आधारितं भवति। संस्कृतशिक्षणस्य सामान्यसिद्धान्तः: स्वाभाविकताया सिद्धान्तः, अभ्यासस्य सिद्धान्तः, रुचेः सिद्धान्तः, सक्रियताया सिद्धान्तः, मौखिककार्यस्य सिद्धान्तः, अनुपातस्य क्रमस्य च सिद्धान्तः, बहुमुखिसिद्धान्तः, भावार्थ अभिव्यक्तेः सिद्धान्तः इति। प्राकृतिकसिद्धान्तः: संस्कृतशिक्षणं प्रकृति मानवजीवनस्य एका स्वाभाविकप्रकृतिः अस्ति। यदि शैशवे एव संस्कृतशिक्षणस्य प्रयासः क्रियते चेत् तर्हि छात्रः सहजतया संस्कृतम् अधीते। संस्कृतशिक्षणस्य शिक्षणाय चतुर्णां कौशलानां स्वाभाविकक्रमः वर्तते। संस्कृतभाषाम् अध्यापयितुं विद्यालये तादृशवातावरणं कर्तव्यं येन छात्राः सरलतया संस्कृतं प्रति उत्सुकाः भवेयुः। अध्ययनार्थं प्रतिदिनं सरलश्लोकानां बालगीतानां च अनुवाचनं सुस्वरवाचनं च कारयति। संस्कृतशिक्षकाः सरलसंस्कृतेः स्वविचारान् प्रकटयितुं छात्रान् उत्साहितं कुर्युः। तदनन्तरम् आगच्छति अभ्यासस्य सिद्धान्तः। संस्कृतभाषाशिक्षणे अभ्यासस्य महती आवश्यकता वर्तते। पाठस्य शुद्ध उच्चारणसहितं पुनः पुनः अभ्यासः करणीयः। रुचिपूर्वकं सतत अभ्यासः करणीयः। अभ्यासं बाधकतत्त्वानि प्रति वैराग्यभावदूरीकरणं संस्कृतशिक्षणाय दीर्घकालिक अभ्यासः अपेक्षितः। अभ्यासः लिखितमौखिकद्विविधः भवति। कठिनानां वर्णानाम् उच्चारणाय वाचनस्य च अभ्यासः, व्याकरणसम्बन्धदोषनिवारणं, संस्कृते विचार अभिव्यक्तेः भाषणस्य अभावः, सरलविषयान् संस्कृते अभिव्यक्तिकरणाय अभ्यासः, पाठस्थकठिनशब्दानां वाक्यानां च उच्चारण अभ्यासः, पद्यानां च शुद्ध उच्चारणवाचनस्य अभ्यासः। तदनन्तरम् आगच्छति रुचिसिद्धान्तः। विद्यालयस्य वातावरणं छात्राणां रुचिपूर्णं स्यात्। छात्राः यदि अधिकाधिकं कालं विद्यालये यापयन्ति तेषां भाषा अध्ययनस्य अधिकम् अवसरः भवति। संस्कृतव्यावहारिकभाषा न भवति, तदर्थम् अध्ययनं विद्यालये सम्भवति। विद्यालये संस्कृताध्ययनस्य रुचिपूर्णं भवति। यदि संस्कृतं रुचिपूर्णं न भवेत् तर्हि छात्राः संस्कृत अध्ययनं परित्यज्यन्ति। अन्ताक्षरी, वादविवादः, भाषण, निबन्धलेखनं, स्वस्वरवाचनं, पाठ्यसहगां क्रियाभिः संस्कृतशिक्षणं रुचिपूर्णं भवति। मौखिकसिद्धान्तः। संस्कृतशिक्षणस्य कार्यं श्रवणेन्द्रियजिह्वया च आरभ्यते। छात्राः प्रारम्भे श्रवणस्य, भाषणस्य च अभ्यासं करोति। अनन्तरं वाचनं, लेखनं च भवति। प्रथमं मौखिकाभिव्यक्तिः अपि कुर्यात्। शब्दानाम् अवबोधनं दृष्ट्वा श्रवणं महत्त्वपूर्णं वर्तते। श्रवणमनननिदिध्यासन इत्यस्मिन् क्रमे भवति चेत् ज्ञानवान् भवति। एवम् उपायेन छात्राः सक्रियाः, उच्चारणशुद्धता, व्याकरणस्य च अवगताः भवन्ति। लिखितकार्यं मौखिककार्यस्य आधारेण स्यात्। तदनन्तरम् आगच्छति समन्वयसिद्धान्तः। समवेतस्वरेण श्लोकानां बालगीतानां च वाचनं कारयेत्। सर्वेषां विषयाणां परस्परं समन्वयः भवति। वर्णशब्दवाक्यानां सम्यक् ज्ञानाय प्रयत्नः समाचरणीयः। छात्राः स्वमित्राणां समन्वयेन, प्रतिवेशिनां समन्वयेन निर्धारिताः भाषाः सरलतया अवगन्तुं समर्थः भवति।